सह प्रमाणिकयः सप्तदैव्याः पूर्वे खाम्बं धामनुदृश्यधीरा अन्वालेभिरेरथ्यो नरस्मिन्न जज्जाग्रतो दूरमुदयति दैवम् वैति दूरङ्गमं ज्योतिघां ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु नपतो मणिखेडो जतने कृण्मन्तव्यदते कुधीराः जतपूर्वां जक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु नमुत चेतो धृतिश्चर्योतिरन्तरमृतं प्रजासु जिस्मान्नरिते किं जनकान्मक्रिय तन्मे मनः शिवसङ्कल्पमस्तु जेनेदं भूतं भुवनं भविकर्मरिक् गृहे मृतेन सर्वं माजेन जिज्ञस्तायत सत्ता होता तन्मे मनः शिवसङ्कल्पमस्तु कामजो गुगे तस्मिन् प्रतिष्ठिता रथलाभा विपारा